नमः सिद्धेभ्यः। ॐ नमः सिद्धेभ्यः। ॐ नमः सिद्धेभ्यः। नमो अरियन्ताणं नमो सिद्धाणं नमो आर्याणं नमो वज्जायाणं नमो लोय सभ्यसाहुडम्। चित्तारि मङ्गलमनन्तं मङ्गलं सिद्धमङ्गलं साहुणं केवलवळकदम्म मङ्गलम्। चित्तारि लोकतमारन्त लोकतमा सिद्ध लोकतमा साहु लोकतमा केवलवळकदम्म लोकतमा। चित्तारि शरणं भवजामि अरन्ते शरणं भवजामि सिद्धे शरणं भवजामि साहु शरणं भवजामि केवलवळकं धम्मं शरणं भवजामि। ॐ नमः भगवते श्रीमते भिक्षणाथ स्मशादेव्य तेजो मूर्तनमा श्री शांतिनाथाय। शांति कराय सर्व पाप अपनाशनाय सर्वनाशनाय सर्वरोग सर्वनाशनाय स अपमत्तुनाशनाय सर्व परकत क्षतमासा सक्षामनाशनाय ओम राम ह्रीं वासी औस नमः। यजमानस्य परिवारस्य सर्वपरिवारस्य सर्व शान्तिं दुष्टिं पुष्टिं कुरु स्वाहा। ॐ नमो भगवते वड्डमा सरस्वा चक्रं गच्छं वासं पासौ डोळम थंबरम ओळमा सविता प्रदक्षरे वर्धमान मंत्र सर्व रक्ष रक्ष भवतु स्वाहा। ॐ नवरते भवतु श्रीमत श्री पार्श्वनाथ तीर्थंकराय द्वादश प्रसुदा शुक्लध्यान भगवता सर्वज्ञ शुंभ शुद्धा बुद्धाय परमात्या परम सुखातुलकमी व्याप्त अनंत संसार चक्र परिवर्तनाय अनंत दर्शन अनंत ज्ञान अनंत श्रद्धा बुद्धा तुलक संग्राय सत्य ज्ञान सुत धन्य फलामंडन सियार का सुत गात आगाति नाशनाय शांति धारा करता रसय। यजमानस्य परिवारस्य चंदनमलजी पहाड़िया चंदनमलजी अजमेरा गोदिया चिंचगढ़ नामदेयस्य समस्त परिवारस्य अजित कुमार जी पहाड़िया परिवार मुंबई नामदेयस्य समस्त परिवारस्य प्रेम कुमार जी बाकलीवाल दुर्ग निवासी परिवारस्य समस्त परिवारस्य कमल पाटिल सुशीला देवी नामदेयस्य छिंदवाड़ा निवासी परिवारस्य तथा आशीष जी गंगवाल नामदेयस्य कौन से गांव के आशीष जी? राजिम आशीष जी गंगवाल राजिम नाम राजिम निवासी परिवारस्य सर्व परिवारस्य पटापट घ्या, पटापट. समस्त परिवारस्य सर्व स्वास्थ्य लाभे दुआतां सर्व रोग शोक संकट आपदा विपदा उपद्रव निवारण हेतुअर्थम समस्त परिवारस्य सर्वे जमानस्य सर्व परिवारस्य समस्त दिगंबर जैन समाज समस्त दिगंबर जैन समाज वर्धा समस्त उपस्थित जन समुदायस्य सर्वे यात्रिगणस्य सर्वदर्शकस्य सर्वे पूजकस्य अस्माकं छिन्छिन्दे नित्य चिंचिता अतिकाम चिंचिता बिंदा शांतिधारक कर्तारस्य परिवारस्य राजेंद्र जी कटारिया कौन से गांव के हैं? कवर्धा नामदेयस्य वर्धा वाले कवर्धा वाले नामदेयस्य समस्त परिवारस्य सर्व परिवारस्य अस्माकं छिन्छिन्द विनिमित मेत्त चिंचिता विनिमित अतिकाम चिंचिता विनिमित रतिकाम चिंचिता विनिमित क्रोध चिंचिता विनिमित अग्निभय चिंचिता विनिमित सशत्रुभय चिंचिता विनिमित सर्वोत्सर्ग चिंचिता विनिमित सर्वविघ्न चिंचिता विनिमित सर्वभय चिंचिता विनिमित व्याधिभय चिंचिता विनिमित चोरभय चिंचिता विनिमित दुष्टभय चिंचिता विनिमित मेघभय चिंचिता माचकभय चिंचिता परमंत्र चिंचिता क्षयरोग क्षयरोग कुष्ठरोग प्ररोग नरमारी गजमारी अश्वमारी गोमारी महेशमारी धनमारी वृक्षमारी पत्रमारी पुष्पमारी फलमारी राष्ट्रमारी देशमारी विश्वमारी सभ्यता साग्नि अग्निवय वेदनीय मोहिनीय कर्माष्टक ओम सदस्य हमारा चक्रवकम तेजल श्री शांति जनानंदरा भव्यानंदना लोकलानंदना सर्वे ग्राम नगर केटकर संभानंदना लोकानंदना देशानंदना।